राधे कृष्ण। ओम श्री गुरुभ्यो नमः। श्रीमन्नारायणीयं दशकं नंबर 61 विप्रपत्नी अनुग्रह। ट्यून मोक्षा। ततश्च वृन्दावनदोति दूरतो वनं गतस्त्वं खलु गोपगोकुलैः हृतन्तरे भक्ततरद्विजाङ्गना कदम्बकानग्रहणाग्रहं वहन् तदो निरीक्ष्य शरणे वनान्तरे किशोरलोकं क्षितितं तृषाकुलम् अधूरतो यज्ञपरान् द्विजान् प्रति व्यसर्जयोदीति वियाचनाय तान् गतेष्वतो तेष्वपिताय तेभिदां कुमारकेष्वोदनयाचिषु प्रभो श्रुतिस्थिरा अभ्यभिनिन्युरश्रुतिं न किञ्चितोचुश्च महीसुरोत्तमाः अनादरत्किन्न धियो हि बालकाः समाययुर्युक्तमिदं हि यज्वसु चिरादभक्ताः खलु ते महीसुराः कथं हि भक्तं त्वयि तैः समर्प्यते निवेदय त्वं गृहिणी जनाय मां दिशेयुरन्नं करुणाकुला इमाः इति स्मिदार्द्रं भवतेरिता गताः ते दारकाधारजनं ययाचिरे गृहीतनाम्नि त्वयि सम्प्रमाकुलाः चतुर्विधं भोज्यरसं प्रगृह्यताः चिरं धृतत्वत्प्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तूर्णमाययुः विलोलपिञ्चं चिकुरे कपोलयोः समुल्लसत्कुण्डलमार्द्रमीक्षिते निधाय बाहुं सुहृदं ससीमनी स्थितं भवन्तं समलोकयन्तताः तदा च काचित् त्वदुपागमोध्यता गृहीतहस्ता दयितेन यज्वनां तदैव सञ्चिन्त्य भवन्तमञ्जसा विवेश कैवल्यमहो कृतिन्यसौ आदाय भोज्यान् अनुगृह्यताः पुनः त्वदङ्गसङ्गस्पृहयो जतीर्गृहं विलोक्य यज्ञाय विसर्जयन्निमाः चकर्त भर्तॄनपिता स्वगर्हणान् निरूप्य दोषं निजमङ्गनाजने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबुद्धतत्त्वैस्त्वमभिष्टुतो द्विजैः मरुत्पुराधीश निरुन्दिमे गतान्। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। राधे कृष्ण।